Archanam is the offering of flowers, prayers, and sacred rituals as an expression of love and devotion. When performed with sincerity, even the smallest offering becomes significant in the eyes of the Lord. Just as Narayana Bhattatri offered Narayaniyam and Pundanam offered his Jnanapana to Lord Guruvayurappan, true Archanam is not just about rituals but about offering oneself completely to the divine. This performance showcases the beauty of heartfelt offerings where devotion takes center stage. Sloka Salila Bhavam followed by song Narayanam Archayamyaham in Ragam Sahana Rupakatalam. सलीलभावम् गुरुमारुतेश्वरम् समस्तसंसार विषादनाशनम् सरोजनेत्रौ नरकासुरान्तकौ सदापि नारायणम् अर्चयाम्यहम् नारायणम् अर्चयाम्यहम् नारायणम् अर्चयाम्यहम् नारायणम् अर्चयाम्यहम् नारायणम् अर्चयाम्यहम् नलिनेशनम् नरकभीषणम् नारायणम् अर्चयाम्यहम् नलिनेशनम् नरकभीषणम् नारायणम् अर्चयाम्यहम् नलिनेशनम् नरकभीषणम् नारायणम् अर्चयामि गुरुपवन पुरविहारिणौ गुरुपवन पुरविहारिणौ गुरुपवन पुरविहारिणौ गुरुपवन पुरविहारिणौ गुरुपवन पुरविहारिणौ गुरुमोग तोगगारिणौ गुरुमोग तोगगारिणौ नारायणौ अर्चयाम्यहम् नलिनेशनम् नरकभीषणौ नारायणम् अर्चयाम्यहम् दधिचोरणौ दलितवारणौ दधिचोरणौ दलितवारणौ दधिचोरणौ दलितवारणौ दधिचोरणौ दलितवारणौ दधिचोरणौ दलितवारणौ दलितासुर दर्पघोषणौ वनतुलसी दामधारिणौ वनतुलसी दामधारिणौ वनतुलसी दामधारिणौ वसुधाजन घोषकारिणौ नारायणम् अर्चयाम्यहम् नारायणौ अर्चयाम्यहम् नलिनेशनम्
नरकभीषणौ नारायणम् अजय